ನಮಸ್ಕಾರ ಭಕ್ತರೇ, ರಾಮನವಮಿಯ ಈ ದಿನ ನಾವು ಶ್ರೀರಾಮ ಆಪದುದ್ಧಾರಕ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಅಂದರೆ ರಾಮನವಮಿಯ ದಿನ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಹಣದ ತಾಪತ್ರಯಗಳು ದೂರವಾಗುತ್ತವೆ. ಇದನ್ನು ಈ ಮಂತ್ರದಲ್ಲಿ ಧನವಾನ್ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯ ಎಂದು ಹೇಳಲಾಗಿದೆ. ಆಪತ್ತುಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ, ಮಹಾಪಾಪವೂ ನಾಶವಾಗುತ್ತದೆ, ಮಹಾಪುಣ್ಯ ಫಲ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಕಾಮಿತ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ. ಇವತ್ತು ಶ್ರೀರಾಮದೇವರ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗಿ ಹಣ್ಣುಕಾಯಿ ಮಾಡಿಸಿ 7 ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಿ ಬನ್ನಿ. ಇವತ್ತಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀ ಅರ್ಜುನರು ಶ್ರೀಕೃಷ್ಣ ದೇವರಿಗೆ ಒಂದು ಪ್ರಶ್ನೆಯನ್ನು ಕೇಳುತ್ತಿದ್ದಾರೆ. ಶ್ಲೋಕವು ಹೀಗಿದೆ: ಅಪರಂ ಭವತೋ ಜನ್ಮ ಪರಂ ಜನ್ಮ ವಿವಸ್ವತಃ ಕಥಮೇತದ್ವಿಜಾನೀಯಾಂ ತ್ವಮಾದೌ ಪ್ರೋಕ್ತವಾನಿತಿ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ. ಅರ್ಜುನನು ಅಂದದ್ದು, ಭಗವಂತನೇ, ನಿನ್ನ ಜನ್ಮವು ಈಗಿನದು, ಸೂರ್ಯನ ಜನ್ಮವು ಪೂರ್ವಕಾಲದ್ದು. ಹೀಗಿರಲು ನೀನು ಅವನಿಗೆ ಮೊದಲು ಈ ಯೋಗವನ್ನು ಹೇಳಿದೆ ಎಂಬುದನ್ನು ಹೇಗೆ ತಿಳಿಯಲಿ ಎಂದು. ಭಕ್ತರೇ, ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ. ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ. ಮಂತ್ರ ಕೇಳುವಾಗ ಶ್ರೀರಾಮ ಜಯ ರಾಮ ಜಯ ಜಯ ರಾಮ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ ಬಹುನಾತ್ರ ಕಿಮುಕ್ತೇನ ಯಂ ಯಂ ಕಾಮಯತೆ ನರಃ. ಧನವಾನ್ ಧನದ ಪ್ರಖ್ಯಸ್ಸ ಭವೇನ್ನಾತ್ರ ಸಂಶಯಃ बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः स भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः। धनवान् धनदप्रख्यः सा भवेन्नात्र संशयः। बहुनात्र किमुक्तेन यं यं कामयते नरः।